वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वासां च कृते स्वागतं व्याहरामि। अहम प्रोफेसर किशोरचंद्र पाढ़ी। इदं त्रयोदशपत्रं ग्रंथस्य नाम भवति लघुशब्देन्दुशेखरः। कारक प्रकरणस्य कानिचित् वार्तिकानि समाश्रित्य अधुना चर्चा करिष्यते। गतिबुद्धि प्रत्यवसानार्थ शब्द कर्मकाणां अणिकर्ता सरणौ इति सूत्रे विद्यमानानि यानि वार्तिकानि तानि समाश्रित्य चर्चा करिष्यते। आदौ पाठस्य मुख्यांशाः एवं भवन्ति। निबह्योर्न नियन्तृकर्तृकस्य बहिर्निषेधः, आदिखाद्योर्न भक्षेः अहिंसार्थस्य न जलपति प्रभृतीनाम् उपसंख्यानं दृशेश्च शब्दायतेर्न इति। आदौ उपक्रमः गत्यर्थक, ज्ञानार्थक, भोजनार्थक शब्द कर्म अकर्मक धातूनां योगे अण्यन्तावस्थायां यः कर्ता अण्यन्तावस्थायां सकर्म स्यात् इत्यर्थके गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम् अणिकर्ता सरणौ इति सूत्रं विरचितं पाणिनिना। अनेन सूत्रेण यद्यपि इष्ट प्रयोगाः सिद्ध्यन्ति तथापि बहवो अनिष्ट प्रयोगाः निष्पद्यन्ते। अतः अनिष्ट प्रयोगाणां वारणाय कात्यायनेन वार्तिकानि विरचय्य अति प्रसक्तं दूरीकृतम्। गतिबुद्धिसूत्रस्य प्रवृत्तिस्थलं संकोचनाय चत्वारि वार्तिकानि स्वीकृतानि। तत्र वार्तिकस्वीकारेऽपि दोषा आपतन्ति, अनिष्टप्रयोगोऽपि सिद्ध्यति। अतः तन्निषेधाय पुनरपि प्रतिषेधवचनं कृतं वार्तिककारेण कात्यायनेन। यथा नियन्तृकर्तृकस्य बहिः अनिषेधः अप्राप्त कर्म संज्ञा विधानाय वार्तिकद्वयं पठितं। यथा जलपति प्रभृतीनाम् उपसंख्यानं दृशेश्च इति। अधुना निबह्योर्न इति यत् वार्तिकम् अस्ति तस्य वार्तिकस्य चर्चा क्रियते। ण्यन्तयोः निबह्योः प्रयोज्ययोः गतिबुद्धिसूत्रेण कर्मसंज्ञा न भवतीति वार्तिकार्थः। निधातुः बहधातुः गत्यर्थकः। अतः गतिबुद्धिसूत्रेण कर्मसंज्ञा प्राप्नोति। अत्र कर्मसंज्ञा वारणाय निबह्योर्न इति वार्तिकं स्वीकृतम्। अत्र निधातुः उदाहरणं भवति नाययति भारं भृत्येन इति। अण्यन्तावस्थायां भृत्यः भारं नयति इति वाक्यम् आसीत्। अत्र कर्ता भृत्यः, कर्म भारं, क्रिया नयति इति। नयति क्रियायाः इण्यन्ते नाययति इति रूपम्। अत्र गतिबुद्धिसूत्रेण भृत्यस्य कर्मसंज्ञा प्राप्ता, परन्तु अनेन वार्तिकेन कर्मसंज्ञा निषिध्यते। अतः अनुक्ते कर्तरि तृतीया इति नियमेन भृत्येन इत्यत्र तृतीया भवति। वह धातुः उदाहरणं वाहयति भारं भृत्येन इति। अण्यन्तावस्थायां
वृत्त्यः भारं वहति इति वाक्यम् आसीत्। अत्र वृत्त्यः कर्ता, वहति क्रियापदं, वहति क्रियायाः ण्यन्ते वाहयति इति रूपम्। वह धातुः गत्यर्थकः, अतः गतिबुद्धिसूत्रेण कर्मसंज्ञा प्राप्ता, परन्तु अनेन वार्तिकेन वृत्त्य इत्यत्र प्राप्ता कर्मसंज्ञा निषिध्यते। वृत्त्यः भारं नयति वहति वा तं स्वामी प्रेरयति इति वृत्त्यः भारं नाययति बाह्ययति इति रूपं सिद्धं भवति। वह धातुः गत्यर्थकत्वाभावात् कर्मसंज्ञा न प्राप्नोति इति शंका आगच्छति। वह प्रापण इति धातुः वर्तते। वह धातुः प्राप्त्यर्थकः, प्राप्तिः न गतिः, निधातुरपि न गत्यर्थकः, अतः ण्यन्तयोः अनयोः प्रयोज्ययोः गतिबुद्धिसूत्रेण कर्मसंज्ञा न प्राप्नोति। प्रापणार्थयोः निवयोः गतित्वाभावात् गतिबुद्धिसूत्रस्य प्रवृत्तिरेव नास्ति। अतः निवयोर्न इति वार्तिकेन कर्मसंज्ञायाः निषेधो नावश्यकः इति शंका। अत्र समाधानं क्रियते। गतिं विना प्रापणं न संभवति। प्रापणे नियमेन विशेषणतया गतिर्भाषते। अतः अनयोः निवयोः गत्यर्थत्वम् अस्त्येव। यथा ग्रामं प्राप्तः इति कथनेन गतिं विना ग्रामस्य प्राप्तिर्न संभवति। अतः निप्रापणे वह प्रापणे इति अनयोः गत्यर्थकत्वात् नाययति बाहयति वा भारं वृत्त्येन इत्यत्र गतिबुद्धिसूत्रेण कर्मसंज्ञा प्राप्नोति। तन्निषेधार्थं निवयोर्न इति वार्तिकं करणीयम्। अत्र नागेशस्य मतम् उपस्थाप्यते। नागेशस्य मते गतिं विनापि प्राप्तिः भवति। प्राप्तेः दृष्टिगोचरी भवति। प्राप्त्यनुकूल व्यापारानुकूल व्यापारः प्रापणं, प्राप्तिश्च संबंधमात्रम्। यथा सुखं प्राप्तः, धनं प्राप्तः, ज्ञानं प्राप्तम् इत्यादौ संयोगाभावेपि प्राप्तेः व्यवहारो दृश्यते। अतः प्राप्त्यर्थकस्य गत्यर्थकत्वाभावात् नियमेन कर्मत्वस्य प्राप्तिरेव नास्ति इति नागेशस्य आशयः। ग्रामं प्राप्तः, ज्ञानं प्राप्तः, सुखं प्राप्तः इत्यादौ प्राप्तेः संबंधमात्ररूपत्वेपि ग्रामं प्राप्तः इत्यादौ संबंधत्वेन भासमानायाः वस्तुतः संयोगरूपायाः प्राप्तेः गतिं विना असंभवात् तत्र गतेः आक्षेपः कृतः। एवञ्च आक्षिप्तगत्या गत्यर्थकत्वं स्वीकृत्य नाययति बाहयति भारं वृत्त्येन इत्यादौ प्राप्तां कर्मसंज्ञां वारणाय निवयोर्न इति वार्तिकं प्रणीतम्। यत्र तु गतिं विना प्राप्तेः संबंधः तत्र गत्यापेक्षत्वं प्राप्तेः नास्ति। यथा धनं प्राप्तः, सुखं प्राप्तः इत्यादौ। वस्तुतः प्रधानगत्यर्थके गमादौ गतिबुद्धिसूत्रस्य चारितार्थ्यात् आक्षिप्तगत्यर्थके
सूत्रम न प्राप्नुयात् अतः वार्तिकमिदं व्यर्थम न्याय सिद्धार्थ अनुवाद एव इति निष्कर्षः। अत्र भाष्यकारस्य मतं समुपस्थाप्यते। अधुना सुखं प्राप्तः इत्यत्र आदिकर्मणि नाम क्रियारंभार्थे आदिकर्मणि अक्तः कर्तरि च इति सूत्रेण अक्त प्रत्ययस्य विधानं कृतं। यदि गतिपूर्वक प्राप्त्यर्थः स्वीक्रियते तदा गत्यर्थ अकर्मक श्लिष सिंह स्थास वस जन रुह जिर्यतिह्यश्च इति सूत्रेण अक्त प्रत्ययस्य विधानं कर्तव्यम् आसीत्। एवं च भाष्यकारस्य आदिकर्मणि अक्त विधानं व्यर्थं स्यात्। अधुना यत् द्वितीयं वार्तिकम् अस्ति नियंतृकर्तृकस्य वहेः अनिषेधः तद्विषये चर्चा क्रियते। नियंता नाम पशुप्रेरकः। नियंता प्राजिता यंता सूतः क्षता च सारथिः इति उक्त्या सारथिरपि गृह्यते न तु पशुप्रेरक मात्रम् इति केषाञ्चित् मतम्। नियंता कर्ता यस्य तादृशस्य वहेः अनिषेधः इति। गतिबुद्धिसूत्रेण प्राप्त कर्म संज्ञा निषेधकं वार्तिकं निबह्योर्न इति। तन्निषेधकं नियंतृकर्तृकस्य वहेरनिषेधः इति वार्तिकम् अर्थात कर्म संज्ञा अभावभावस्य प्रतियोगी रूपत्वेन कर्म संज्ञा भवति अनेन वार्तिकेन। उदाहरणं यथा वाहयते रथं वाहांसुतः इति। वहन्ति इति वाहः नाम अश्वाः रथं वहन्ति तान् सूतः प्रेरयति। अत्र वाहः प्रयोज्यकर्ता रथं तस्य इष्टतमं कर्म वहन्ति क्रियापदं वहन्ति इत्यस्य ण्यन्ते वाहयति इति रूपं प्रयोज्यकर्ता सूतः तस्य एकवचनत्वात् वाहयति इति एकवचनान्तम्। अत्र प्रयोज्यकर्तुः कर्मसंज्ञायां वाह इत्यत्र द्वितीया बहुवचने वाहानिति रूपम्। अतः वाहयति रथं वाहांसुतः इति प्रयोगः उपपन्नः। गतिं विना प्रापण असंभवेन वहेः गतित्वं नयतेस्तु गति उपसर्जनं प्रापणं वाच्यम् इति निधातुः गत्यर्थत्वम् अस्त्येव। तृतीयं वार्तिकं भवति आदिखाद्यो वर्ण इति। कुत्रचित् अदि इत्यस्य स्थाने आदि इति उल्लेखो दृश्यते अर्थात ण्यन्तस्थानुकरणं कृतं। वस्तुतः अदि इति प्रयोगः समीचीनः यतो हि इक्स्थिपौ धातुनिर्देश इति नियमेन केवलात् धातुरेव इक् निर्देशः न तु ण्यन्तात्। ण्यन्तयोः अनयोः आदिखाद्योः प्रयोज्ययोः गतिबुद्धिसूत्रेण कर्मसंज्ञा न भवति इति वार्तिकार्थः। आदिखाद्ययोः भक्षणार्थकत्वात् प्रत्यवसानार्थकत्वेन गतिबुद्धि इति सूत्रेण प्राप्तां कर्मसंज्ञां वारणाय अधिखाद्यो वर्ण इति वार्तिकं प्रारब्धम्। उदाहरणं यथा
आदयति खादयति वा अन्नं बटुना इति। अण्यन्तावस्थायां बटुः अन्नम् अत्ति खादति वा इति वाक्यम् आसीत्। अत्र बटुः प्रयोज्यकर्ता, अन्नम् इष्टतमं कर्म, अत्ति खादति इति क्रियापदम्, अत्ति खादति इति अनयोः एण्यन्ते आदयति खादयति इति रूपम्। बटुः अन्नम् अत्ति खादयति वा तं कश्चन प्रेरयति इति अर्थे प्रत्यवसानार्थधातु योगे गतिबुद्धि सूत्रेण बटुरित्यत्र प्राप्तां कर्मसंज्ञाम् अधिखद्योरण इति वार्तिकं बाधते। अतः प्रयुज्ये कर्तरि बटुरित्यत्र कर्तृकरणयोरिति सूत्रेण तृतीया भवति। तदनन्तरम् अपरं वार्तिकं भक्ष्येः अहिंसार्थस्य न इति अधुना आलोच्यते। कर्मसंज्ञा निषेधाय वार्तिकमिदं स्वीकृतम्। अहिंसार्थक भक्ष्यधातुः अण्यन्तावस्थायां यः कर्ता अण्यन्तावस्थायां स कर्मसंज्ञको न भवति इति वार्तिकार्थः। भक्ष्यधातुः प्रत्यवसानार्थकः, अतः गतिबुद्धिसूत्रेण कर्मसंज्ञा प्राप्ता। कर्मसंज्ञा वारणाय वार्तिकम् इदं प्रारब्धम्। उदाहरणं यथा भक्षयति अन्नं बटुना देवदत्तः। बटुः अन्नं भक्षयति इति अण्यन्तावस्थायां वाक्यरूपम् आसीत्। अत्र बटुः कर्ता, अन्नं तस्य इष्टतमं कर्म, भक्षयति क्रिया, भक्षयति इत्यस्य णिजन्तेऽपि भक्षयति इति रूपम्। यतोहि भक्ष्यधातुः चुरादिगणीयः। अतः स्वार्थिक णिच् प्रत्यये भक्षयति इति रूपम्। तत्र प्रेरणार्थे हेतुमती च इति सूत्रेण पुनः णिच् प्रत्ययो भवति। एवं च नेरनिटि इति सूत्रेण प्रथम णिच् प्रत्ययस्य लोपो भवति। अतएव णिजन्तेऽपि भक्षयति इति रूपम्। बटुः अन्नं भक्षयति तं देवदत्तः प्रेरयति इति भक्षयति अन्नं बटुना देवदत्तः। अत्र प्रत्यवसानार्थक भक्ष्यधातु योगे प्रयोज्य कर्तुः बटुः इत्यत्र गतिबुद्धिसूत्रेण कर्मसंज्ञा प्राप्ता, किन्तु भक्ष्येः अहिंसार्थस्य न इति वार्तिकेन तस्याः कर्मसंज्ञायाः निषेधो भवति। एवं च कर्तृकरणयोः तृतीया इति सूत्रेण तृतीया विधाने बटुना इति रूपम्। तथा च भक्षयति अन्नं बटुना इति प्रयोगः साधुः। अहिंसार्थस्य किम् इति प्रश्नः आगच्छति। अत्र वार्तिके अहिंसार्थस्य इति पदम् उपात्तम्। अस्य किं प्रयोजनम् इति जिज्ञासा उदेति। अहिंसार्थक भक्ष्यधातु योगे कर्मसंज्ञा विधानम् अस्य प्रयोजनम्। उदाहरणं भक्षयति बलिवर्दांसस्यम् इति। अण्यन्तावस्थायां बलिवर्दाः सस्यं भक्षयन्ति इति वाक्यम् आसीत्। अत्र बलिवर्दाः कर्तृपदं, सस्यं कर्मपदं, भक्षयति इति क्रियापदं। बलिवर्दाः सस्यं भक्षयन्ति, तान् चैत्रः प्रेरयति। भक्षयति बलिवर्दान् सस्यम् इति जातम्। अत्र प्रयोज्यस्य कर्तुः बलिवर्दस्य कर्मत्वेन द्वितीया विभक्ति भवति। अर्थात् हिंसाफलके भक्षणे भक्ष्यः वृत्तिः। क्षेत्रस्थानां
यवादीनां भक्ष्यमाणानां हिंसा बुद्ध्या परकीय सस्य भक्षणे परो हिंसितो भवति तत्स्वामिनो अत्र हिंसा द्रष्टव्या इति नागेशेन उक्तम्। हिंसांगे भक्षणे भक्ष्ये वृत्तिः हिंसांग इत्यस्य बहुब्रीहि समासः हिंसा दुख उत्पत्ति अनुकूल व्यापारः सा अंगम फलम यस्य इत्यर्थः। तदनन्तरम् अपरं वार्तिकं भवति जल्पति प्रभृतीनाम् उपसंख्यानम्। अप्राप्त कर्म संज्ञा विधानार्थं वार्तिकमिदं स्वीकृतम्। अत्र प्रवृत्ति शब्दः सादृश्यार्थकः सादृश्यं च एकार्थबोधकत्व रूपम्। अतः जल्पादि धातु योगे अणौ यः कर्ता अणौ स कर्म संज्ञः स्यात् इति वार्तिकार्थः। गतिबुद्धि सूत्रेण प्रयोज्य कर्तुः कर्मत्वं प्राप्तम्। तद कर्मत्वम् अनेन वार्तिकेन विधीयते। उदाहरणं यथा जलपति भाषयति वा धर्मं पुत्रं देवदत्तेन पुत्रो धर्मं जलपति भाषते वा तं देवदत्तः प्रेरयति। अत्र ण्यन्त धातु योगे प्रयोज्यस्य पुत्रस्य अनेन वार्तिकेन कर्म संज्ञा विधीयते। अपरं वार्तिकं दृशेश्च इति। ण्यन्त दृश धातु योगे प्रयोज्य कर्तुः कर्म संज्ञा प्राप्ता। अतः दृशेश्च इति वार्तिकेन कर्म संज्ञा विधीयते। तथा च अप्राप्त कर्म संज्ञार्थं वार्तिकमिदं प्रणीतम्। उदाहरणं यथा दर्शयति हरिं भक्तान् भक्ताः हरिं पश्यन्ति तान् दर्शयति इत्यर्थः। अत्र ज्ञानरूप फलाश्रयत्वेन हरेः कर्मत्वं भक्ताः प्रयोज्यकर्ता ण्यन्ते प्रयोज्यकर्तुः भक्तः इत्यस्य कर्म संज्ञायां द्वितीया। दृश्धातोः ज्ञानार्थकत्वात् गतिबुद्धि सूत्रेण एव कर्म संज्ञा स्यात्। तथा च वार्तिकमिदं न करणीयम् इति शंका उदेति। वस्तुतः सूत्रे वृद्ध्यर्थ पदेन ज्ञान सामान्यर्थक धातूनाम् एव ग्रहणं भवति। दृशेः ज्ञान विशेषार्थकत्वात् गतिबुद्धि सूत्रेण कर्म संज्ञा न प्राप्ता। अतः वार्तिकं प्रणीतम्। तदनन्तरं शब्दायतेर्न इति वार्तिकं तद्विषये आलोच्यते। शब्दं करोति इति अर्थे शब्द वैर कलह अभ्र कण्व मेघेभ्यः करण इति सूत्रेण क्यं प्रत्यये ततः हेतुमती च इति सूत्रेण णिच् प्रत्ययो भवति। अत्र अकर्मकत्वात् प्रयोज्य कर्तुः गतिबुद्धि सूत्रेण प्राप्त कर्मत्वम् अनेन वार्तिकेन निषिध्यते। उदाहरणं यथा शब्दाययति देवदत्तेन देवदत्तः शब्दं करोति तम् अन्यः प्रेरयति। अत्र प्रयोज्यकर्ता भवति देवदत्तः। अत्र कर्म संज्ञायाः अभावात् अनुक्ते कर्तरि तृतीया इति भवति। देवदत्तः इत्यत्र तृतीया विभक्तौ देवदत्तेन इति प्रयोगः सिद्ध्यति। शब्दायतेर्न इति वार्तिकं व्यर्थम् इति नागेशस्य मतम्। शब्दायतेर्न इति निषेधः व्यर्थः इति नागेशस्य मतं भवति। यतोहि शब्द क्रियाणाम् इति अर्थे देवदत्तः क्रन्दते तम् अन्यः प्रेरयति। देवदत्तः शब्दायते तम् अन्यः प्रेरयति।
इति अर्थे वाययति शब्दाययति क्रंदयति नाम प्रतिषेध इति वार्तिकेन प्राप्तायाः कर्मसंज्ञायाः निषेधः उक्तो भाष्ये। परंतु शब्द कर्मक पदस्य शब्द संज्ञकार्थम आश्रित्य निषेधो न कृतः यतो हि शब्द संज्ञक पक्षे कर्म संज्ञायाः प्राप्तिरेव नास्ति। त्यङन्त शब्दाय धातौ शब्द कर्मणः अंतर्भूतत्वात् अकर्मकं भवति इति यदोक्तं तदपि न समीचीनम्। यदि धात्वर्थे शब्द कर्म संगृहीतं भवति तर्हि क्रंदते इत्यत्रापि धात्वर्थे कर्मणः अंतर्भूतत्वात् अकर्मकं भवति। अतः अकर्मकत्वात् प्राप्तायाः प्रतिषेधो वक्तव्यः। तथैव शब्दाययति इत्यत्रापि निषेधः करणीयः। शब्दाय धातोः अकर्मकत्वे किमपि प्रमाणं नास्ति। अतः अकर्मकत्वाभावात् गतिबुद्धिसूत्रेण कर्मसंज्ञापि न प्राप्नोति। तथा च कर्मसंज्ञा निषेधार्थं वर्तिकं नावश्यकम् इति नागेशस्य अभिप्रायः। गत्यादि सूत्रे नियमस्य सजातीयपेक्ष्यत्वं प्रदर्शितम्। गतिबुद्धि इति सूत्रं नियमार्थं, नियमश्च सजातीयपेक्षः। सकर्मकाणां चेत् गत्यादीनामेवेति नियम शरीरम्। यतो हि गत्यादीनां चतुर्णां धातूनां सकर्मकत्वात्। यद्यपि कर्मणोः अविवक्षायां गत्यादि अर्थाः धातवः अकर्मकाः, तथापि शब्दकर्मणः सर्वदा सकर्मकत्वात् तत्साहचर्येण गत्यर्थकानां सकर्मकानाम् एव ग्रहणम्। अकर्मक पदार्थ निरूप्यते अधुना। सकर्मकाणां चेत् गत्यादीनामेवेति नियम स्वीकारे सूत्रे अकर्मक ग्रहणं व्यर्थीभूय ज्ञापयति यत् येषां देशकालादिभिन्नं कर्म न संभवति ते अत्र अकर्मकाः धातवः इति बोधयति। अकर्मक पदघटक कर्म पदेन देशकालादिभिन्न कर्मणः एव ग्रहणं भवति। तेन माशम् आशयति देवदत्तेन इत्यादौ कर्मत्वं भवति। माशम् आस्ते देवदत्तः इति अणिजन्तावस्थायां वाक्यस्वरूपम्। आसधातुः अकर्मकः। अत्र देशकालादि अतिरिक्तम् अन्यत् किमपि कर्म न संभवति। अतः देवदत्तः प्रयोज्यकर्ता। निजन्ते गतिबुद्धिसूत्रेण कर्मसंज्ञायां देवदत्तः इत्यत्र द्वितीया विभक्तिः। एवं च मासम् आस्यते इत्यत्र माशरूपकर्मसत्वेपि अकर्मकपदेन भावे लकारो भवति। एवं च देवदत्तेन पाचयति इत्यादौ कर्मत्वं न भवति। पच धातुः सकर्मकः। अत्र कर्मणः अविवक्षायाम् अपि अकर्मकत्वेन ग्रहणं न भवति। अकर्मकपदेन अविवक्षितकर्मणां ग्रहणं न भवति। कर्मणः अविवक्षा द्विधा भवति। यथा तद अन्वय योग्य धात्वर्थ त्यागात् द्वितीयं भवति। सत्येव तस्मिन् अर्थे तत्र संबंधित्वेन अन्वय विवक्षणात् इति। अर्थात फलांश त्याग पूर्विका विवक्षा कर्मणः संबंधत्वेन विवक्षा पूर्विका अविवक्षा कयटमतम् अनुसृत्य दीक्षितेन एतत् प्रत्याख्यातम्।
अत्र नागेशस्य मतम् उपस्थाप्यते। नागेश मते प्रकृत सूत्रे च अकर्मकपदेन अविवक्षितकर्मणोः अपि ग्रहणं भवति। अतएव कृतपूर्विकटम् इत्यादौ कर्मणः अविवक्षया अकर्मकत्वेन भावे अक्तप्रत्ययः उत्पद्यते। भाष्येऽपि अत्र कटकर्मणः अविवक्षा स्वीकृता। अविवक्षितकर्मणामपि अकर्मकपदेन ग्रहणं भवति। केदारं लावयति इति प्रयोगस्य अतः उपपत्तिः भवति। देवदत्तः केदारं लुनाति इति वाक्यस्य देवदत्तकर्तृगतव्यापारस्य किं देवदत्तः इति प्रश्ने इति वाक्येन गौणत्वप्रदर्शनाय केदारम् इति कर्मणः कर्तृत्वं व्यपदिश्यते। अतः लूयते केदारः स्वयमेव इति प्रयोगः सुपपन्नः। केदारः स्वयमेव लूयते तं यज्ञदत्तः प्रेरयति इति यज्ञदत्तः केदारं लाभयति इति वाक्यं साधु। अत्र लुयच्छेदने इति धातुः यद्यपि अकर्मकः तथापि कर्मणः अविवक्षायां भावे लकारो विधीयते। तेन लूयते केदारः इति प्रयोगः उपपद्यते। लुयो धातुः अर्थान्तरे वृत्तिः न भवति इति विषये विचारः उपस्थाप्यते। लूयते केदारः इति वाक्ये स एव छेदनार्थको लुय धातुः इति तत्त्वप्रतिभिज्ञा भवति। अतः लुयो धातोः अर्थान्तरे वृत्तिः न स्वीकर्तुं शक्यते। नदी वहति इत्यत्र अर्थान्तरे वृत्तिं स्वीकृत्य वह धातुः अकर्मकः भवति। प्रसवनार्थे वह धातुः अकर्मकः। भारं वहति देवदत्तः इत्यत्र वह धातुः सकर्मकः। नदी वहति इत्यत्र सोऽयं प्रापणार्थको धातु इति प्रतिभिज्ञा न भवति। कर्मणः शेषत्वविवक्षया अपि अकर्मकत्वम् इति विविच्यते। देवदत्तः मातरं स्मरति इत्यत्र मातरम् इति कर्मणः अविवक्षया देवदत्तः मातुः स्मरति इति वाक्यं भवति। अत्र स्मृधातोः अकर्मकत्वात् भावे प्रत्ययो विधीयते। तेन मातुः स्मर्यते इति वाक्यम् उपपन्नम्। अधिगर्थ इति सूत्रे भाष्ये एतत् स्पष्टं भवति। इत्थम् अविवक्षितकर्मणाम् अपि अकर्मकपदेन ग्रहणं भवति इति प्रमाणम् उपस्थाप्य कयटादिमतं प्रत्याख्यातं नागेशेन। इत्थं सर्वेषां वार्तिकानां विचारः उपस्थापितः। अधुना पाठ्यस्य सारांशः उपस्थाप्यते। गतिबुद्धिसूत्रे सप्तवार्तिकानि स्वीकृतानि दीक्षितेन सिद्धान्तकौमुद्यां कर्मसंज्ञा निषेधाय चत्वारि वार्तिकानि पठितानि। कर्मसंज्ञा अभावस्य अभावार्थकर्मकम् एकं वार्तिकं पठितम्। अप्राप्त कर्मसंज्ञा विधानाय वार्तिकद्वयम् उपन्यस्तम्। नागेशमते निवह्योर्ण इति वार्तिकं नावश्यकम्। प्राप्त्यर्थकस्य गत्यर्थत्वाभावात् कर्मसंज्ञा न प्राप्नोति, अतः निषेधो व्यर्थः। नागेशमते शब्दायतेर्ण इति वार्तिकं व्यर्थम्। क्यङ्गन्त शब्दाय धातोः अकर्मकत्वेन किमपि प्रमाणम् अस्ति। येषां देशकालादिभिन्नं कर्म न संभवति ते अत्र अकर्मकाः, न तु अविवक्षितकर्माणः इति कयटदीक्षितादीनां मतम्। नागेशमते अविवक्षितकर्मणोऽपि अकर्मकपदेन ग्रहणं भवति। एतदर्थे
कृतपूर्विकटम् इति भाष्य प्रयोगः प्रमाणम् इति सम्।